डिं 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 कतडिम्बडिम्बडमरूपाणो सदा यस्य वे फुं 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 कतसर्पजालहृदयं गं गं च घण्टारवम् वं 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 कतबम्बबम्बवहनं कारुण्यपुण्यात्परम् भं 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 कतबम्बबम्बनयनं ध्यायेत् शिवं शङ्करम् यावत्तोयधराधराधरधरा धाराधरा भूधरा यावच्चारु सुचारु चारु चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यसः यस्याग्रे द्राट द्राट द्रुट द्रुटममलं टं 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 टटम् तेलं तेलं तु तेलं कुकु कुकु कुकुं खं खं शखं खं डं षडं षडुडं षडु हि चकितं भूपकं भूयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं खट्वाङ्गचसितं सितश्च वृषभः कर्णे सिते कुण्डले गङ्गाफने सिता जटा पशुपतिश्च नद्रः सितो मूर्धनि सोऽयं सर्वसितो ददातु विभवं पापक्षयं सर्वदा पापक्षयं सर्वदा डिं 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 कतडिम्बडिम्बडमरूपाणो सदा यस्य वे फुं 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 कतसर्पजालहृदयं गं गं च घण्टारवम् वं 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 कतबम्बबम्बवहनं कारुण्यपुण्यात्परम् भं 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 कतबम्बबम्बनयनं ध्यायेत् शिवं शङ्करम् यावत्तोयधराधराधरधरा धाराधरा भूधरा यावच्चारु सुचारु चारु चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यसः यस्याग्रे द्राट द्राट द्रुट द्रुटममलं टं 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 टटम् तेलं तेलं तु तेलं कुकु कुकु कुकुं खं खं शखं खं डं षडं षडुडं षडु हि चकितं भूपकं भूयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं खट्वाङ्गचसितं सितश्च वृषभः कर्णे सिते कुण्डले गङ्गाफने सिता जटा पशुपतिश्च नद्रः सितो मूर्धनि सोऽयं सर्वसितो ददातु विभवं पापक्षयं सर्वदा पापक्षयं सर्वदा डिं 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 कतडिम्बडिम्बडमरूपाणो सदा यस्य वे फुं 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 कतसर्पजालहृदयं गं गं च घण्टारवम् वं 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 कतबम्बबम्बवहनं कारुण्यपुण्यात्परम् भं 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 कतबम्बबम्बनयनं ध्यायेत् शिवं शङ्करम् यावत्तोयधराधराधरधरा धाराधरा भूधरा यावच्चारु सुचारु चारु चमरं चामीकरं चामरम् यावत् रावण राम राम रमणं रामायणे श्रूयताम् तावत् भोग विभोग भोगमतुलं योगायते नित्यसः यस्याग्रे द्राट द्राट द्रुट द्रुटममलं टं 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 टटम् तेलं तेलं तु तेलं कुकु कुकु कुकुं खं खं शखं खं डं षडं षडुडं षडु हि चकितं भूपकं भूयनालम् ध्यायस्ते विप्रगाहे सवसति सबलः पातु वः चन्द्रचूडः गात्रं भस्मसितं सितं च हसितं हस्ते कपालं सितं खट्वाङ्गचसितं सितश्च वृषभः कर्णे सिते कुण्डले गङ्गाफने सिता जटा पशुपतिश्च नद्रः सितो मूर्धनि सोऽयं सर्वसितो ददातु विभवं पापक्षयं सर्वदा
पापक्षयं सर्वदा। ॐ